ॐ श्रीनृसिंहः पुष्कराक्षः कराळविकृताननः विकृतानः हिरण्यकशिपोर्वक्षो विदारणनखांशुकः प्रह्लादवरदः श्रीमानप्रमेय अभक्तजनसंहारी भक्ता नामभयप्रदः ज्वालामुखस्तीक्ष्ण भयङ्करः

आभिचार क्रिया हन्ता प्रक्ष्मण्यो भक्तवत्सलः समुद्रसलिलत्राताहालाहल विशीर्ण कृत वोचः प्रपूरिता शेषचराचर जगत्त्रयः हृषी केशो ना सर्वज्ञः नास्ति कप्रत्ययार्थाय हिरण्यकशिपोरग्रे ना सभास्तम्भसमुद्भवः उग्रो निज्वालमाली सुतीक्ष्णो भीमदर्शनः दग्धाखिल जगज्जन्तुः कारणम् जगतामपि आधारः सर्पभूतानाम् ईश्वरः सर्वहारकः विष्णुर्जिष्णुर्जगद्धाता बहिरन्तः प्रकाशकः योगि योगो योगविदुत्तमः स्रष्टा हर्ता त्राता व्योमरूपी जनार्दनः चिन्मय साक्षी गुणातीतो गुणात्मकः पाशविच्छेद कृ कर्ता सर्पपापविः व्यक्ता, व्यक्ता सूक्ष्मः सदसदात्मकः अव्ययः शाश्वतोऽनन्तो विजयी परमेश्वरः मायावी मरुदाधारो निमिशोक्षर निमिषोऽक्षर एव च अनादिनिधनो नित्यः परब्रह्माभिधायुतः प्रक्माभिधायुतः शङ्ख चतुर्भुजः पीताम्बरधरः स्रग्वी कौस्तुभाभरणोज्ज्वलः श्रियाध्यासित वामाङ्कः श्रीवत्सेन विराजितः प्रसन्नवदनः शान्तो लक्ष्मीप्रिय परिग्रहः वासुदेवोऽर्हसत् पुष्पैः प्रक्लादे प्रपूजितः उद्यत्कन कनाकारभीषिताखिल कना दिङ्मुखः गच्छन् वीरासनासीनः कठोर कुटिलेक्षणः दयिते यक्ष तवक्षो दण्डताण्डवः निटिल श्रुत घर्माम्बु सम्भूत वज्रसिंहो महामूर्तिर्भीमो भीमपराक्रमः स्वभक्तार्पितकारुण्यो बहुधो बहु रूपवान् एवमस्तोत्तर शतम् नाम्नाम् बृहरि नरकेसरिणा ना दत्तम् स्वप्ने शेषाय धीमते सर्वपापप्रशमनम् सर्वोपद्रवनाशनम् सर्वो आयुरारोग्यसम्पत्ति पुत्रपौत्र प्रवर्धनम् त्रिकालम् एककालम् वा पठन् सिद्धिमवाप्नुयात् यस्तु शृङ्खलया बद्धः पाशैः कारा गृहेऽथवा सहस्रम् पाठयेत् प्रमुच्यते शत्रुभिः पीडितो यस्तु कण्ठ वसन् आदिदित्याभिमुख तिष्ठन् ऊर्ध्व शतम् चपेत् सहरे दहितान् शीघ्रमेव चाटनम् भवेत् महाव्याधिपरिग्रस्तो चपेत्, हरिहरालये स पुमा व्याधिना प्रविमुच्यते। यत्र कुत्र यथा शक्ति श्रीकामी सततम् जपेत् षण्मा साक्षियमाप्नोति प्रकृतिम् चैवा न रगराक्षसैः प्राप्ते भयेशता वृत्त्या तत्क्षणात् स यम् यम् चिन्तयते कामम् तम् तम् काममवाप्नुयात् अकामी पठते यस्तु सततम् विजितेन्द्रियः सर्वपापविनिर्मुक्तः स याति परमाम् गतिम्